ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्मिनः श्वेतः श्वेताक्षोरुद्रावतपतये कर्णायामा आवलितारोद्रानवो रूपः पाजन्य शुद्धस्नानं समर्पयामि। भगवान को दूध से स्नान कराएंगे। ओम पयः पृथिव्यां पयो कधिकपयोद्यन्तरिक्षे पयोदाः पयसुतिः प्रतिशासन्तवयम् कामधेनु समुत्पन्नं सर्वेषां जीवनं परं पावनं हेतुस्तापय स्नानं सर्वयामि। साम्बुसदा शिवाय नमो नमः। महामृत्युंजयाय नमो नमः। शुद्धस्नानं सर्वयामि। स्नानान्तेन भगवान महामृत्युंजयाय रुद्राय त्रायुकं जमनग्नेः कश्यपततायुकं देवीकुदायुकं तन्नस्तायुकं महामृत्युंजयाय नमो नमः। दधि स्नानम ओम दधि क्रावणो अकारिकं विष्णुस्वादिनः सुरविनो मुखाकर्पणाय गुंगितारिकता वयसस्तोतमद्भूतं मधुरालं सुजीवं दद्यानीतं मया देवं स्नानार्थं प्रतिगहितां नमः। शम्भवाय च मयो भवाय नमः। शंकराय च महेश्वराय नमः। शिवाय च शिवतराय च महामृत्युंजय देवताभ्यो नमो नमः। हम आपोष्टामयो भोस्तान उदेरातना महेरणास्त्रे यवहति पात्मा तस्मा कुंजतापो संसाचनः। ओम दधि क्रावणो अकारिकं विष्णुस्वादिनः सर्विनो मुखाकर्पणाय गुंगितारिकता वयसस्तु समुद्भूतं मधुरालं सजीवं दद्यानीतं मया देवं स्नानार्थं प्रतिगहितामाके नमः। शम्भवाय च मयो भवाय नमः। शंकराय च महेश्वराय नमः। शिवाय च शिवतराय च महामृत्युंजय देवताभ्यो नमो नमः। शुद्धस्नानं शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्मिनः श्वेतः श्वेताक्षोरुद्रावतपतये कर्णायामारुद्रानवो रूपः पाजन्यः घृतस्नानम् ओम नवनीतसमुत्पन्नं सर्वसन्तोषकारकं घनं तुभ्यं प्रसामि स्नानार्थं प्रतिगहितां नमः। शम्भवाय च मयो भवाय च नमः। शंकराय च महेश्वराय च नमः। शिवाय च शिवतराय च त्रायुकं जमनग्नेः कश्यपततायुकं देवीकुदायुकं तन्नस्तायुकं भगवान को शहद से स्नान कराएंगे। ओम मधुवातारितायते मधुचरन्त सन्दवः मार्देनः सन्तोकदेः मधुरक्षमतोकसो मधुमत्पार्थिवकुम्भजः मधुदौरस्मनः पिता मधुमान्नो वनस्पति मधुमास्तु तुर्यः मातरिकावो भवन्तु नः। तरो पुष्पासमुद्भूतं स्वादो मधुरं मधु तेजापुष्टिकरद्दिव्यं स्नानार्थं प्रतिगहितां मधुस्नानान्तेन शुद्धस्नानम्। ओम आपोष्टामयो भोस्तानो उदेरात्ना महेजनाचिक्रेयो भवति पास्मा तस्मा कुंदितापो जनयताजनः शुद्धस्नानं समर्पयामि। शुद्धस्नानान्तेन शक्रास्नानम्। ओम इक्षुक्षा समुद्भूतां शक्रापचाकारिकं मलापहारिकं दिव्यं स्नानार्थं प्रतिगहितां नमः। शम्भवाय च मयो भवाय च नमः। शंकराय च महेश्वराय च नमः। शिवाय च शिवतराय च महामृत्युंजयाय रुद्राय त्रायुकं जमनग्नेः कश्यपततायुकं यद्देवीकुदायुकं तन्नस्तायुकं महामृत्युंजयाय रुद्राय शुद्धजलस्नानं। शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्मिनः श्वेतः श्वेताक्षो कर्णायामा आवलितारोद्रानवो रूपः पाजन्यः गन्धोदकस्नानं। त्रायुकं जमनग्नेः कश्यपततायुकं देवीकुदायुकं तन्नस्तायुकं महामृत्युंजयाय नमो नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्तेन शुद्धजलस्नानं। शुद्धस्नानान्तेन भस्मस्नानम्। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनामित्युर्मुक्षीयमामृतात्। महामृत्युंजयाय नमः। शुद्धस्नानम्। शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्मिनः श्वेतः श्वेताक्षोरुद्रावतपतये कर्णायामारुद्रानवो रूपः पाजन्यः नमः। शम्भवाय च मयो भवाय च नमः। शंकराय च महेश्वराय च नमः। शिवाय च शिवतराय च त्रायुकं जमनग्नेः कश्यपततायुकं देवीकुदायुकं तन्नस्तायुकं महामृत्युंजयाय नमो नमः। महाकालेश्वराय नमो नमः। ओम गंतद्वारां दुरादर्शां नित्यपुष्टां कृष्णेभिः स्मरन् सर्वभूतानां कामिहोपवैश्रियं महामृत्युंजयाय रुद्राय त्रायुकं जमनग्नेः कश्यपततायुकं देवीकुदायुकं तन्नस्तायुकं महामृत्युंजय देवताभ्यो नमो नमः। गंधद्वारां दुरादर्शां
नित्यपुष्टां कृष्णीं ईश्वरीं सर्वभूतानां तामिह भवेस्यम् अक्षन्नवीमन्तः प्रिया अदुकरसभावनकामति गवागणक्षराणि समर्पयामि पुष्पं समर्पयामि मालत्यासुगन्धिनी मालत्यादिगमतमयतः पुष्पाणा पूजार्थं प्रतिगयितां मां महामृत्युञ्जयाय नमो नमः महाकालेश्वराय नमो नमः वृत्तिकालेश्वराय नमो नमः पुष्पमाल्यां समर्पयामि धूपम् अर्पयामि ओं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मङ्गलकार्येषु सर्वदा आरार्तिकं तिथलीकरणं आरती के आसपास जल घुमाएंगे भगवान को आरती देंगे देवम दद्यात आप स्वयं आरती ले लीजिएगा महामृत्युंजयाय महारुद्राय नमो नमः महाकालेश्वर देवताभ्यो नमो नमः अनेन कथेन यथाशक्ति यथा भक्तिकतेन दुर्लभ्येता नमः तत्सत् महाकाल देवता अर्पणमस्तु महामृत्युंजयाय नमो नमः महाकालेश्वर देवताभ्यो नमो नमः ओं भूर्भुवस्सुवः ओं त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं मारुभारुकमेव वन्दना मृत्योर्मुक्षीयमामृतारं स्वाहा भावों साजुम हो ओं महामृत्युंजयाय नमो नमः महाकालेश्वर महाकाल देवता सर्व मनोकामना परिपूर्ण करे आयु आरोग्यता प्रदान करे भगवान महाकाल।